संपर्कित करेंगे संपर्कित करते संपर्कित करेंगे संपर्कित करे अनिमा मंडल साइड भाई साइड रानीगोपाल पात्र रानीगोपाल पात्र मणिशंकर भाई मणिशंकर पटनायक समर्पित करें नीलकंठ घोष समर्पित करें अमरेंदु दास राजकुमार दास समर्पित करते उत्कल भाषायाः उत्कल संस्कृते ओडिशा राज्यस्य सर्वविध कल्याणस्य ये साधक प्रवरः पंडित गोपबंधु दास महोदयस्य जन्मपीठ अस्माकं कृते तीर्थभूमि भवति श्वाण्डो ग्रामं प्रति गत्वा तत्रैव विविध प्रकल्पानि दर्शनं कृत्वा पुनः आगतवन्तः अतः बहु विलम्ब जातः तदर्थम् अहं क्षमायाचनां करोमि अन्येक कारणतः क्षमायाचनां करिष्यामि तद्भवति अहं भवन्तः सर्वे संस्कृत विद्वांसः संस्कृत छात्राः अध्यापकाः गवेषकाः जीवनव्यापी अध्ययन अध्यापन शोध कार्यम् अनुसन्धानानि कर्तुम् आगच्छन्ति परन्तु अहं न तु संस्कृत विद्वान् अहं केवलं संस्कृत मातु सेवा निमित्तं श्रद्धा निवेदन निमित्तम् अत्रैव उपस्थितं भवामि संस्कृते मम अनुष्ठानिक शिक्षा नगण्यं महाविद्यालये संस्कृत न पठितवान् तदर्थं मनसि बहु विषादम् अनुभवामि केवलं भवादृशानां विद्वज्जनानां पण्डितानां सङ्गलाभबलेन आशीर्वादबलेन अस्य संस्कृत महाविद्यालयस्य गौरव विश्वविदिते पुण्डरीकाक्ष मिश्र महोदयः इस्य महाविद्यालयस्य अध्यक्षरूपेण कार्यं कृतवन्तः तत्तु अस्माकं कृते एक तीर्थभूमि भवति भवादृशानां विद्वज्जनानां समीपे यदा अहं वक्तुं प्रयासं करिष्यामि वास्तविकतया संकुचित अनुभवं करोमि संस्कृत भाषा इत्युक्ते किम् एक भाषा न भवति केवल एक भावप्रकाशस्य माध्यम न भवति एक महा आंदोलन महाशक्ति महातेजपुञ्ज केचन कथयन्ति संस्कृत भाषा देवभाषा केचन कथयन्ति अमृत भाषा अमृतवाणी गिर्वाणवाणी वास्तविकतया अहं बोधुं न पारामि तदा चिन्तयामि संस्कृत भाषा किमर्थं देवभाषा इदानीं नासा मध्ये बहु अनुसन्धानं कृत्वा अस्माकं विश्वासस्य पुष्टिं करोति किं भवति अन्यान्य भाषा कृत्रिम भाषा तथा आङ्ग्लो भाषा केचन स्कलार् पंडिताः उपविश्य एकदिने निर्धारणं कृतवन्तः एतद् भवति माइक एतद् भवति टेबल एतद् भवति चेयर ते निर्धारणं कृतवन्तः एक कृत्रिम भाषा मानव निर्मित भाषा परन्तु संस्कृत भाषा तथैव विद्वज्जनानां द्वारा निर्मितं न भवति तथा आलोक परमाणु गमनसमये कम्पन स्पन्दनं भवति सेकेंड मध्ये 3 लाख किलोमीटर पर्यन्तं गन्तुं पारयति गमन समय घर्षण जनित यत् शब्द निर्गमनं भवति तद् भवति अस्माकम् ओंकार सदृशः तद् यदा पृथ्वी अक्षपते घूर्णनं भवति यत् शब्द निर्गमनं भवति तद् चण्डी मध्ये बीज मन्त्र भवति आम् तथैव न भवति परन्तु एकदा अस्माकं परमानन्द भ्रातॄणाम् आग्रहः आगच्छति सस् द्विचक्रेण गत्वा रसगोलकं 20 रूप्यकाणि व्ययं कृत्वा आगत्य भोजनं कृतवान् तद् भवति इफेक्टिव् डिमाण्ड् कः कथयति अहं सन्यासी भविष्यामि पत्नी महोदयानां समीपे गत्वा कथयति प्रिये अहं सन्यासी भविष्यामि धीरे धीरे वैराग्यस्य अभ्यासं करिष्यामि पत्नी कथयति तथैव वैराग्याभ्यासं भविष्यति भगवान् बुद्धदेवस्य हृदये वैराग्य आगच्छति स सुन्दरी पत्नी अतुल ऐश्वर्य शिशुपुत्रं त्यक्त्वा रात्रौ गतवान् तथैव यदि भवतः अंतरे एक पागलपन न आगच्छति एक दुर्वार आवेग न आगच्छति
केवल प्रताप षडंगी महोदयेन कृते भाषणं दत्त्वा विश्वविद्यालये कदापि न गमिष्यति। कथं कृतवान् पंडित मदन मोहन मालवीय स कोई एमएलए एमपी भूत्वा कृतवान् वा नहीं। ये विश्वविद्यालयं कृतवान् ते कदापि राजनीतिकनेता न भवति। अस्माकं फकीरोण विश्वविद्यालये कथं भवति चिन्तयतु। अतः केवल कथनमाध्यमेन दायित्व समाप्य ये गमिष्यन्ति ते कदापि विश्वविद्यालयस्य दर्शनमपि न कर्तुं पारयति। मम वचन किञ्चित् कठोरं भवितुं पारयति, परन्तु किं करिष्यामि? बाल्यावधि एषः अभ्यासः अप्रियस्यापि पथ्यस्य वक्ता श्रोता च नहीं। प्रथमतया भाषा, अनन्तरं व्याकरणम्। एक रिक्शा चालक, एक श्रमिक, एक मूर्ख व्यक्ति स्वमातृभाषया अनर्गलं वक्तव्यं ददाति, परन्तु सामान्यतया व्याकरणगत त्रुटि न भवति। स व्याकरणं न अधीतवान्, परन्तु श्रुत्वा सः कथयति। कथन अभ्यासः। संस्कृत कदापि श्रवणार्थं सुयोगं नास्ति। विद्यालये अस्माकम् उत्कलप्रदेशे संस्कृत विद्यालय अथवा महाविद्यालये संस्कृत पाठन पद्धति अत्यंत भ्रमात्मक मारात्मक। पंडिताः कथं पाठयन्ति? एक संस्कृत परिच्छेद पाठयन्ति, तदनन्तरं समास अन्वय संधि विच्छेद कारक विभक्ति कारक इत्यादि निर्णयं कृत्वा स्वमातृभाषा ओडिया भाषया अनुवादं करोति। तथैव संस्कृत भाषा कथन सामर्थ्य कदाचित् वर्धनं न भविष्यति, आत्मविश्वासमपि न आगच्छति। अहं दृष्टवान् बारम्बारम् अस्माकं विश्वविद्यालयेन अध्यापकः, प्राध्यापकः, महाविद्यालयस्य अध्यक्षः, संस्कृतस्य विभागीय मुख्यः ते आगत्य मञ्चोपरि भाषणं ददन्। किं कथयति? मन्यः सभापतयः, मञ्चस्थ अतिथयः, पुरतः संवेष्टितः श्रोतारः, इदानीम् अहं वेदान्ते विज्ञानं विषये आलोचनां करिष्यामि, परन्तु भवन्तः सर्वे संस्कृतं बोद्धुं न पारयन्ति। संस्कृत क्लिष्टा भाषा, अतः अहम् ओडिया भाषया कथयामि अथवा आङ्ग्लभाषया कथयामि चेत्, परन्तु विनम्रतापूर्वक स कदाचित् सत्य स्वीकारं न करिष्यति। स कदाचित् न करोति। अनभ्यासात् अहं मम PhD डिग्री प्राप्य अपि अहं संस्कृतभाषया घण्टाद्वयं वक्तुं न पारयामि, अतः अहम् ओडिया भाषया कथयामि। स्वकीय अक्षमता कदापि न प्रकटयति। भवन्तः मूर्ख, संस्कृत बोद्धुं न पारयति, क्लिष्ट भाषा, अहं विद्वान्, अतः भवन्तः कृते दया कृत्वा अहम् ओडिया भाषया कथयामि। किमर्थं न कथयति? अनभ्यासात्। संस्कृतस्य श्रवणं न भवति, चर्चा न भवति, अभ्यासं न भवति। इदानीम् अहं कुमार इत्यादि वदति सः निरन्तरं प्रतापसरे सन्ति। अहं कदापि संस्कृतेन न कथयामि, अतः समीचीनरूपेण संस्कृतं वक्तुं न पारयामि। संस्कृतस्य अभ्यासं नास्ति, परन्तु ते कथयन्ति, ते निरन्तरं कथयन्ति, अभ्यासमस्ति। अस्माकं संस्कृत अध्यापकाः छात्राः अधिकांशतया संस्कृतं न वदन्ति। अतः किं भवति? छात्राः चिन्तयन्ति आङ्ग्लभाषा अध्यापकः आङ्ग्लभाषा अनिर्गलं वदति, हिंदी भाषा अध्यापकः हिंदी भाषा निरन्तरं वदति। संस्कृत अध्यापकः किमर्थं न वदति? संस्कृत भाषा एक कथनयोग्य भाषा न भवति। देवभाषा, वन्दनीय भाषा, पूजनीय भाषा, आराधना योग्य भाषा, परन्तु कथनयोग्य भाषा न। अतः संस्कृत पठनस्य, कथनस्य, सम्भाषणस्य, अभ्यासस्य आवश्यकता नास्ति। अस्माकं ट्रैबल लैंग्वेज वनवासिनां भाषा इदानीं जीवितं भवति, सहस्राधिकवर्ष यावत् जीवितं भवति। लिपिरूपं 30 वर्षात् पूर्वम् आगच्छति। इतः पूर्वं लिपि अपि न आसीत्, परन्तु भाषा जीवितं कथं? सम्भाषणमाध्यमेन। बहु सहस्रवर्षात् पूर्वम् अस्माकं देशे संस्कृतभाषा लोकभाषारूपेण प्रचलिता आसीत्। अन्यथा सहस्र नाटकाः, काव्याः किमर्थं रचितवन्तः अस्माकं पूर्वजाः? यदि जनानां भाषा न भवति तर्हि नाटकस्य प्रयोजनं किं केवल राजप्रसादे राजेन्द्रवर्गाणाम् आमोद प्रमोद निमित्तम् ईदृशी विशाल साहित्यस्य निर्माणं कृतवन्तः। संस्कृतभाषा लोकानां भाषारूपेण प्रचलितम् आसीत्। इदानीं नानाविध आञ्चलिकभाषाणाम् आविर्भावकारणतः संस्कृतभाषायाः प्रयोजनं न्यूनं भवति, परन्तु आञ्चलिक भाषा स्थित्वा अपि संस्कृतस्य समाधानं वयं कर्तुं पारयामः। संस्कृत भाषा यदि पुष्टं भवति, अन्य समस्त आञ्चलिक भाषा पुष्टं भवति। यथा तनोर्मूलेन जलसेचनं कृत्वा समग्र तरोः कलेवरं वयं वर्धनं कर्तुं पारयामः, तर्हि संस्कृतभाषा विश्वभाषा जननी स्वरूपा। अस्माकम् आङ्ग्लभाषा अपि संस्कृतसम्भवा। मातृशब्दतः
माटर माटेर लैटिन ग्रीक मध्ये होता मादर शब्द आगच्छति आङ्ग्लभाषा पीटर शब्दतः पीटर पाटेर फादर तथैव आगच्छति भ्रातर शब्दतः ब्रदर द्वितर शब्दतः डटर पथ शब्दतः पात पंच शब्दतः पंच मानव शब्दतः मैन बहु शब्दतः काप तथैव सहस्राधिक आङ्ग्लो शब्दः साक्षात् संस्कृत शब्दः अतः यदि वयं संस्कृत शिक्षां करिष्यामः किं लाभं जनाः पृच्छन्ति किम् उद्योगं मिलिष्यति वा चाकरी मिलिबो किम् आङ्ग्लभाषा पठनेन उद्योगस्य ग्यारण्टी अस्ति नास्ति परन्तु संस्कृतभाषा पठने अस्ति कथं यदि संस्कृतभाषा अध्ययनं करिष्यामः विविध शाखा अस्ति वास्तुशास्त्र अस्ति आयुर्वेद अस्ति कर्मकाण्ड अस्ति साहित्य अस्ति व्याकरण अस्ति योगशास्त्र अस्ति सर्वेपि विभागे उद्योगस्य बहुविध सम्भावना अस्ति यदि आयुर्वेद पठिष्यन्ति चिकित्सकरूपेण नियुक्तिः भवितुं पारयति स्वगृहे अपि फार्मासी निर्माय अर्थोपार्जनं कर्तुं पारयति परन्तु मेडिकल साइंस पठित्वा स्वगृहे फार्मासी निर्माणं कर्तुं न पारयति परन्तु आयुर्वेद फार्मासी गृहे कृत्वा औषधं प्रस्तुतं कृत्वा लक्षरूप्यकाणि उपार्जनं करोति योगशास्त्र पठिष्यति देशे विदेशे तु समादर भवति लक्षकोटिरूप्यकाणि उपार्जनं कर्तुं पारयति स्वामी रामदेव श्री श्री रविशंकर कोटि कोटि सहस्र कोटि रूप्यकाणि उपार्जनं कुर्वन्ति योगमार्गे व्याकरणं यदि पठित्वा उद्योगं मिलितुं पारयति साहित्य पठित्वा उद्योगं मिलितुं पारयति कर्मकाण्ड माध्यमेन देशे विदेशे लक्ष लक्ष रूप्यकाणि उपार्जनं कर्तुं पारयति समग्र विश्वे डिमाण्ड् अस्ति भारतीय कर्मकाण्डवित् गच्छतु प्रतिमास 10 लाख रूप्यकाणि उपार्जनं भवति विदेशे ये प्रवासी भारतीयाः सन्ति तेषां कर्मकाण्डनिमित्तं ते नूतनं दत्वा कर्मकाण्डवित् निमन्त्रणं संस्कृते तु उपार्जनस्य व्यवस्था अस्ति परन्तु केवल उपार्जन मानवजीवनस्य उद्देश्यं न उपार्जन अस्माकम् आवश्यकता जीवनस्य लक्ष्यं भवितुं न पारयति उपार्जन आवश्यकता इत्युक्ते किम् अस्माकं शरीरनिर्वाहः सामाजिकनिर्वाहः उपार्जनस्य परन्तु जीवनस्य लक्ष्य एक महती चेतनायाः अभिव्यक्ति चेतना अभिव्यक्ति निमित्त संस्कृत साहित्ये विराट आधारं वर्तते आङ्ग्लभाषया नासीत् संस्कृते यथा वयं कथयामः मातृदेवो भव पितृदेवो भव अतिथिदेवो भव आचार्यदेवो भव स्वामी विवेकानन्द संलग्नं कृतवान् मूर्खदेवो भव दरिद्रदेवो परन्तु आङ्ग्लसाहित्ये तथैव नास्ति मातुः पितुः सेवा निमित्तं श्रवण कुमार समस्त जीवनं बलिदानं आङ्ग्लभाषा किं भवति एक फादर्स डे वन मदर्स डे इन ए ईयर वर्षेभ्यः केवल दिवसद्वयं मातुः पितुः दर्शननिमित्तं गत्वा तर्हि सः आदर्शपुत्रः भवति अस्माकं देशे तत् कुलाङ्गारः तथैव अद्य एक मन्दिरस्य संलग्न भोजनालयं भोजनं कृतवन्तः पाहालः कति जनाः आगत्य समय नमस्कारं कृत्वा फोटो नीतवान् एक व्यक्ति आगत्य कथितवान् स मम वैफ् शी इज ए ग्रेट एडमायरर अहं कृतवान् वैफ् इत्युक्ते किं स्त्री किमर्थं न कथयति धर्मपत्नी किमर्थं न कथयति केचन कथयति स मम मिसेस् अहं कथयामि मिसेस् शब्दस्य अर्थः किं पत्नी न कृपया डिक्शनरी दर्शनं करोतु मिसेस् मीन्स् ए मैरिड लेडी भवतः पत्नी न तो विवाहित न हम आंग्ल संस्कृति प्रभावेन किं किं न कृतवान् पाश्चात्य ज्ञान मदिरा प्रमत्त उन्मत्त युवाः इदानीम् आंग्ल संस्कृते प्रभावेन निमज्जितं भवति ते अस्माकं भारतीय संस्कृति प्रति विमुखः वयं तु आंग्लो जनानाम् अधिकारतः मुक्तं परन्तु आंग्लो संस्कृते अस्माकं मुक्तिनिमित्तं पुनः एक स्वाधीनता संग्रामस्य आवश्यकता भवति अन्नं न कथित्वा ते कथयन्ति राइस् व्यञ्जनं न कथित्वा कथयन्ति करी स्त्रीं न कथित्वा कथयन्ति मिसेस् अथवा वैफ् किमर्थम् यदि मम्मी डैडी न कथयति तर्हि अस्माकं जीवनं व्यर्थं भवति विवाहः भवतु व्रतोपनयनं भवतु अथवा गणेश सरस्वती पूजा भवतु आङ्ग्लभाषायां निमन्त्रणपत्रं मुद्रणं कृत्वा ते वितरन्ति
अस्माकं उड्या असेल हीनमन्यता बलेन जाते उद्धारं स्वाभिमानस्य आवश्यकं वर्तते। भगवान श्री कृष्णेन उक्तं गीता शास्त्रे श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानलाभनिमित्तं मूल्यबोधत्रयाणां ते वर्णनं कृतं। प्रथमतया श्रद्धा। कथं श्रद्धा? नचिकेता वत्स इमपुरे गत्वा मृत्यु समीपे सत्यलाभनिमित्तं दिवसत्रयं केवलं दण्डानम् अभवत्। यमराजस्य सह कर्मचारिणः आगत्य कथितवन्तः, भो ऋषिकुमार कृपया अस्माकं लजिंग मध्ये स्थास्यतु, चमत्कार भोजनमस्ति, परन्तु केवलं दण्डायमानं भूत्वा दिवसत्रयव्यापी। तत्र यमराज आगत्य दिवसत्रयात् अनन्तरं क्षमायाचनां कृतवन्तः। अहं प्रवासे गतवन्तः, हे ऋषिकुमार कृपया क्षम्यतां, वरत्रयाणां नीत्वा मत्कृते कृपा। उपनिषत् वदति किमर्थं स दण्डायमानं भूत्वा दिवसत्रयं यापितवान्? श्रद्धा आविवेश, श्रद्धा लक्ष्य स्थिरं, सत्यलाभं करिष्यामि। यमराज नानाविध प्रलोभनं। यमराज पृष्टवान्, किं वरपृच्छतु? प्रथमवरद्वयेन सामान्य विषयं उक्तवान्। अन्तिमवरेण कथयति, भो यमराज, केचन कथयन्ति मृत्यु अनन्तरम् अस्माकं समग्र अस्तित्वस्य विलयः भवति। केचन कथयन्ति नहीं नहीं, अस्माकं पंचभौतिक शरीर पंचमहाभूते विलयं भवति, परन्तु अस्माकं वास्तविक अस्तित्वम् अस्माकम् आत्मा अनादि अनन्तश्च सस्तस्य। सत्य किं? यमराज कथयति, एतत् तत्तु अत्यन्तं दुर्विज्ञेयं वत्स, देवाः अपि न जानन्ति। कृपया अस्य वरस्य त्यागं कृत्वा अन्यवरं पृच्छतु। अनिमादि अष्टसिद्धि प्राप्तुम् इच्छति वा? अमरावतीपुरस्य ऐश्वर्यं प्राप्तुम् इच्छति वा? अथवा इंद्रपद प्राप्तुम् इच्छति वा? चलति नहीं नहीं, किम् अनेन वरेण अमृतत्व लाभं भविष्यति वा? ईश्वर दर्शनं भवितुं पारयति? नहीं नहीं, न वा। क्षीणे पुण्ये मर्त्य लुकं विशन्ति, पुनः मर्त्यपुरं प्रति आगच्छति पुण्यस्य। अतः अनेन वरेण मम प्रयोजनं नास्ति। अन्ततो गत्वा स समग्र ब्रह्मज्ञानं लाभं कृत्वा आगतवान्। नचिकेता यदा आगच्छति तर्हि यमराज कथयति, उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत। स्वामी विवेकानंद आंग्ल भाषा से अनुवादं कारयति, rise awake and stop not till the goal is reached। जागृते महामन्त्र दत्तवान् यमराज। तथैव अस्माकं जागृतेः आवश्यकता अस्ति। जागृति किमर्थम्? अस्माकम् अवक्ष्यमाण संस्कृति संरक्षणार्थम्। अस्माकं संस्कृतेः आधारः किम्? यदा वयं सर्वे ज्ञान वितरणं विस्मृत्य त्यक्त्वा ज्ञान वितरण परंपराया ज्ञानस्य उपरि विशेष एक जाति विशेषस्य अधिकार स्थापितवन्तः, तदा अस्माकं संस्कृतेश्च अवक्ष्यम् अभवत्। यदि केवल ब्राह्मण जातीनाम् अधिकारः भविष्यति संस्कृत भाषा, तर्हि संस्कृतस्य मृत्यु अपरिहार्यः। कोऽपि रक्षा कर्तुं न पारयति। वास्तविक एक उदाहरणं अहं दास्यामि। भगवान् व्यासदेवेन वेदानां संकलनं कृतवान्। ततः पूर्वं वेदं श्रुत्वा जनाः धारितवान्। वेदस्य कोऽपि लिपिरूप न आसीत्। श्रुत्वा गुरुपरम्पराक्रमेण, परन्तु व्यासदेव दृष्टवान् जनानां श्रुतिशक्तेः ह्रासो भवति। अतः स देवनागरी लिपि माध्यमेन वेदानां संकलनं कृतवान्। वेदस्य कोऽपि रचयिता नास्ति। परमात्मा अनंत ज्ञान समस्त। यथा न्यूटन दृष्टवान् ग्राविटेशनल लॉ, तथैव ते दृष्टवन्तः। तदा आगच्छति रुचिनां नाम स दृष्टमात्रः, लिखित रचयिता न भवति। तत्त्वमसि एक ऋषि दृष्टवन्तः तत्त्वमसि, केवलं विजुअलैजेशन। ऋषयः मन्त्रद्रष्टारं न तु वेदस्य कारणं, न कश्चित् वेदकर्तारं वेदस्मर्ता चतुर्थम्। अतः व्यासदेव चतुर्विभागीकरणं कृत्वा वेदानां संकलनं कृतवान्। वेदानाम् आपातविरोधीनि मतवादानां सामञ्जस्य विधाय व्यासदेवेन एक तर्कशुद्ध शास्त्र रचितवान्। तद्भवति व्याससूत्र, वेदान्तसूत्र, ब्रह्मसूत्र अथवा सारसूत्र। पुनः अष्टादश महापुराणानि रचितानि। विश्वस्य सर्वश्रेष्ठ महाग्रन्थ, महाकाव्य, महाशास्त्र, लक्ष्य श्लोकात्मक श्रीमद् महाभारत रचितवान्। तन्मध्ये दर्शन शास्त्र, अध्यात्म शास्त्र, धर्म शास्त्र, अर्थशास्त्र, योग शास्त्र, निर्माण शास्त्र सर्वमेव समाविष्टः।
दीपस्तंभ स्वरूप महाभारत मध्ये विश्वस्य दर्शन शास्त्र शिरोमणि श्रीमद् भगवत गीता अपि सन्ति। पुनः व्यासस्य मनसि अशांति आगच्छति। सः चिन्तितवान् अहं सामान्य जनता निमित्तं श्रमिकानां निमित्तं किं कृतवान् एतद् भवति बौद्धिकजनानां। अतः व्यासः पुनः आन्तरिक प्रेरणायाः विश्वस्य सर्वश्रेष्ठ भक्ति ग्रन्थ श्रीमद्भागवतम्। व्यासस्य माता कौन? व्यासस्य माता भवति एक वनवासी नारी धीवरकन्या और व्यासस्य पिता ब्राह्मण ऋषि। अतः वेदानाम् उपरि शस्त्राणाम् उपरि ब्राह्मणस्य यथाधिकारमस्ति तथैव वनवासिनाम् अस्ति, धीवराणाम् अस्ति, सामान्यजनानाम् अस्ति। अस्माकं ऋषिवर्गः कृणन्तु विश्वमानमिति महान् उद्घोषेण समग्र जगत् गुञ्जायमानं कृत्वा विश्व ज्ञानालोक वितरण निमित्तं स्पर्धां पोषणं कृतवान्। परन्तु मध्ययुगे अस्माकं ज्ञानगृहे वयं चाबी दत्त्वा ज्ञानस्य विस्तारं सीमितं कृतवन्तः। तदर्थ भारतस्य अधःपतनम्। स्वामी विवेकानन्द कथयति विस्तारो हि जीवन संकोचने वर्तते, परहित चेष्टा ही जीवन, परहित चेष्टा अभाव ही वर्तते, प्रेम ही जीवन नाहि वर्तते। लव इज लाइफ, हेट्रेड इज डेथ, स्ट्रेंथ इज लाइफ, वीकनेस इज डेथ, एक्सपेंशन इज लाइफ, कंट्रैक्शन इज डेथ। वयं सर्वे संकुचितमभवत्। अतः भारतस्य अधःपतनमभवत्, भारतीय संस्कृते अधःपतनमभवत्, भारतीय संस्कृति संस्कृत भाषा या अवक्षम। अतः पुनः भारतस्य पुनर्जीवन निमित्तम् अस्माकं संस्कृतेः पुनर्जीवनस्य आवश्यकता। भारतीय संस्कृति विश्वव्यापी प्रचारं भवति। इदानीं पश्यतु, केचन भारतीयजनाः विदेशे गत्वा अस्माकं संस्कृतेः प्रचारमाध्यमेन समग्र विश्वस्य श्रद्धा आकर्षणं कुर्वन्ति। संस्कृतमपि सर्वजनभाषा भवति। कथं भविष्यति? केवल सम्भाषणमाध्यमेन। यदि अस्माकं छात्राः शिक्षकाः प्रतिदिनं अत्यन्त घण्टाद्वयं संस्कृतेन सम्भाषणं करिष्यन्ति तर्हि संस्कृतस्य समग्रं वर्धनं भविष्यति। सम्भाषणमाध्यमेन कथनसामर्थ्यविवर्धनं भविष्यति, वक्तृत्वसामर्थ्यवर्धनं भविष्यति। यदा सर्वे संस्कृतेन कथयिष्यन्ति तर्हि संस्कृतप्रति जनानाम् आदरं भविष्यति। विद्यालय महाविद्यालये संस्कृत छात्राणां संख्यावर्धनं भविष्यति। संख्यावर्धनमाध्यमेन भवतः उद्योगमपि सिद्धं भविष्यति। अन्यथा संस्कृतस्य सुरक्षा असम्भवा। सर्वे मिलित्वा किं ग्रामे ग्रामे संस्कृत शिबिर चालयितुं पारयन्ति। केवल कतिपय संस्था अमृतवाणी लोकभाषा संस्कृतवाणी करते। एक जन आन्दोलनस्य आवश्यकता। सर्वे संस्कृत विषये कथयन्ति। संस्कृतं महान् भाषा इति कथयन्ति। संस्कृते न वदन्ति, संस्कृतं न वदन्ति। स्वामी विवेकानंद कथयति वेदेषु श्रूयते आशिष्टो दृढिष्टो बलिष्ठो मेधावी अर्थात् दृढ़ बलवान बुद्धिमान उत्साहयुक्तश्च नरः एव ईश्वरं प्रतिगन्तुं समर्थः। अतोऽहं ब्रवीमि भवतां भावी जीवनं निश्चेतुम् अयमेव कालः। अतः यत् पुष्पम् अनवमृदितं प्रत्यग्रोपहृतम् अशुष्कं च तत्तु भगवतः परमेश्वरस्य चरणयोः समर्थते। स तु तदेव स्वीकरोतु। आगच्छन्तु, विशेषतः युवाः छात्राः सर्वे मिलित्वा इतिहास परिवर्तनकरणाय प्रचेष्टां करिष्यामः। मनसि प्रचण्ड आत्मविश्वासः, हृदये प्रचण्ड श्रद्धा, स्वाभिमानस्य मूर्तिमान् स्वरूपं भूत्वा संस्कृतमातुः सेवा निमित्तं संस्कृतस्य प्रचार प्रसार निमित्तम् अस्मिन् अवकाशे प्रचण्ड कार्यं संस्कृत पत्रिकायाः सदस्य निर्माणं, संस्कृत स्नेहमिलनमण्डलिः, संस्कृत सम्भाषण वर्गाणां चालक, संस्कृत प्रचारक निमित्तं शिक्षा समाप्य अंततः वर्षद्वयं निमित्तं संस्कृत प्रचारक रूपेण कार्यं कर्तुम् आगच्छन्ति। डॉक्टर कुमार मिश्र तेषां कृते व्यवस्थां करिष्यति। अवश्य व्यवस्था। हमारे प्रिय सांसद महोदय।